ऋणमोचन मंगल स्तोत्र। मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः, स्थिरासनो महाकायः सर्वकर्मावरोधकः, लोहितो लोहिताक्षश्च सामगाणां कृपाकरः, धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः, अंगारको यमश्चैव सर्वरोगापहारकः, वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत्, ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभम्, कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः, न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अंगारको महाभाग भगवन् भक्तवत्सल, त्वां नमामि ममाशेष मृण्माशु विनाशयः। ऋणरोगादिदारिद्र्यं येच्छान्ये ह्यपमृत्युवः, भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्रदुराराध्य भोगमुक्तो जितात्मनः, तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा, तेन त्वां सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः, ऋणदारिद्र्यं दुःखेन शत्रूणां च भयात् ततः। एभिर्द्वादशभिः श्लोकैर्यस्तौति च धरासुतं, महतीं श्रियमाप्नोति ह्यपरो धनदो युवा। इति श्री ऋणमोचन मंगल स्तोत्र संपूर्णम्।